ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾನು ಶ್ರೀ ಗುರು ಬೃಹಸ್ಪತಿಗಳ ಒಂದು ಅತ್ಯಂತ ಅಪರೂಪದ ಮತ್ತು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಗುರುವಾರದ ದಿನ ಕೇಳಿದ್ರೆ ಆರೋಗ್ಯ ರಕ್ಷಣೆಯಾಗುತ್ತದೆ, ಮಾನಸಿಕ ಹಾಗೂ ಶಾರೀರಿಕ ಬಲ ವೃದ್ಧಿಯಾಗುತ್ತದೆ, ರಾಜರ ರೀತಿ ಜೀವನ ಸಾಗಿಸುವ ಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಸಂತಾನಹೀನರಿಗೆ ಸಂತಾನ ದೊರೆಯುತ್ತದೆ, ಸದ್ಬುದ್ಧಿ ಬರುತ್ತದೆ ಮತ್ತು ಭಕ್ತಿ ಮಾಡಲು ಆಸಕ್ತಿ ಹುಟ್ಟುತ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಭಕ್ತಿ ಇಲ್ಲದೆ ದೇವರ ಪೂಜೆ ಮಾಡಿದರೆ ಅಥವಾ ನಾಮವನ್ನು ಜಪಿಸಿದರೆ ಅಥವಾ ಮಂತ್ರಗಳನ್ನು ಕೇಳಿದರೆ ಫಲ ಸಿಗುತ್ತದೋ ಇಲ್ಲವೋ ಎಂದು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಒಬ್ಬರು ಶಿಷ್ಯರು ಗುರು ತುಳಸೀದಾಸರ ಬಳಿಗೆ ಬಂದು ಹೇಳಿದರು, ಗುರುಗಳೇ, ನಾನು ದೇವರ ನಾಮವನ್ನು ಜಪಿಸುತ್ತೇನೆ, ಆದರೆ ನನಗೆ ಅಷ್ಟೊಂದು ಭಕ್ತಿಯಿಂದ ನಾಮವನ್ನು ಜಪಿಸಲು ಸಾಧ್ಯವಾಗುತ್ತಿಲ್ಲ ಎಂದು. ಅದಕ್ಕೆ ಗುರು ತುಳಸೀದಾಸರು ಹೇಳಿದರು, ನೀನು ಭೂಮಿಯಲ್ಲಿ ಬೀಜವನ್ನು ಹಾಕಿದಾಗ ಅದು ನೆಟ್ಟಗೆ ಬೀಳಬಹುದು ಅಥವಾ ಸೊಟ್ಟಗೆ ಬೀಳಬಹುದು, ಆದರೆ ಆ ಬೀಜದಿಂದ ಖಂಡಿತವಾಗಿ ಗಿಡವು ಮೊಳಕೆಯೊಡೆಯುತ್ತದೆ. ಅದೇ ರೀತಿ ನೀನು ದೇವರ ನಾಮವನ್ನು ಜಪಿಸಿದಾಗ ನೀನು ಬೀಜವನ್ನು ಭೂಮಿಯಲ್ಲಿ ಹಾಕುತ್ತಿರುವ ರೀತಿ ಅದು ಅವಶ್ಯವಾಗಿ ಫಲವನ್ನು ಕೊಡುತ್ತದೆ ಎಂದು ಹೇಳಿದರು. ಹಾಗಾಗಿ ಭಕ್ತಿ ಮಾಡಿದರೆ ಅದು ಯಾವತ್ತೂ ವ್ಯರ್ಥವಾಗುವುದಿಲ್ಲ. ಆದರೆ ಭಕ್ತಿಯಿಂದ ನಾಮವನ್ನು ಅಥವಾ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದರೆ ತುಂಬ ಉತ್ತಮ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ ಮತ್ತು ದೇವರೇ ಸಿಗುತ್ತಾರೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಆಶ್ಲೇಷ ನಕ್ಷತ್ರವು ಎಷ್ಟನೇ ನಕ್ಷತ್ರ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ 10ನೇ ನಕ್ಷತ್ರ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶೋಭಾ ನಾಗರಾಜ್. ಶೋಭಾ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗುರು ಬೃಹಸ್ಪತಿಗಳ ತಂದೆಯ ಹೆಸರೇನು? ಎ ಅಂಗೀರಸ ಮುನಿಗಳು, ಬಿ ಕೌಂಡಿನ್ಯ ಮುನಿಗಳು, ಸಿ ಶಾಂಡಿಲ್ಯ ಮುನಿಗಳು, ಡಿ ಕಂಶ ಮುನಿಗಳು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ದೇವಗುರು ಬೃಹಸ್ಪತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಬೃಹಸ್ಪತಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಪೂಜೆಗೆ ಬೆಳ್ಳಿ ತಟ್ಟೆಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಬೆಳ್ಳಿ ತಟ್ಟೆಯನ್ನು ಖರೀದಿಸಬಹುದು. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्द ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಭಕ್ತ್ಯಾ ಬೃಹಸ್ಪತಿಂ ಸ್ಮೃತ್ವಾ ನಾಮಾನೇತಾನಿ ಯಃ ಪಠೇತ್ ಅರೋಗೀ ಬಲವಾನ್ ಶ್ರೀಮಾನ್ ಪುತ್ರವಾನ್ ಸ ಭವೇನ್ನರಃ ದಯಾಕರಃ ಸೌಮ್ಯಮೂರ್ತಿಃ ಸುರಾರ್ಚ್ಯಃ ಕುಂಕುಮದ್ಯುತಿಃ. ಭಕ್ತ್ಯಾ ಬೃಹಸ್ಪತಿಂ ಸ್ಮೃತ್ವಾ ನಾಮಾನೇತಾನಿ ಯಃ ಪಠೇತ್ ಅರೋಗೀ ಬಲವಾನ್ ಶ್ರೀಮಾನ್ ಪುತ್ರವಾನ್ ಸ ಭವೇನ್ನರಃ ದಯಾಕರಃ ಸೌಮ್ಯಮೂರ್ತಿಃ ಸುರಾರ್ಚ್ಯಃ ಕುಂಕುಮದ್ಯುತಿಃ. ಭಕ್ತ್ಯಾ ಬೃಹಸ್ಪತಿಂ ಸ್ಮೃತ್ವಾ ನಾಮಾನೇತಾನಿ ಯಃ ಪಠೇತ್ ಅರೋಗೀ ಬಲವಾನ್ ಶ್ರೀಮಾನ್ ಪುತ್ರವಾನ್ ಸ ಭವೇನ್ನರಃ ದಯಾಕರಃ ಸೌಮ್ಯಮೂರ್ತಿಃ ಸುರಾರ್ಚ್ಯಃ ಕುಂಕುಮದ್ಯುತಿಃ. ಭಕ್ತ್ಯಾ ಬೃಹಸ್ಪತಿಂ ಸ್ಮೃತ್ವಾ ನಾಮಾನೇತಾನಿ ಯಃ ಪಠೇತ್ ಅರೋಗೀ ಬಲವಾನ್ ಶ್ರೀಮಾನ್ ಪುತ್ರವಾನ್ ಸ ಭವೇನ್ನರಃ ದಯಾಕರಃ ಸೌಮ್ಯಮೂರ್ತಿಃ ಸುರಾರ್ಚ್ಯಃ ಕುಂಕುಮದ್ಯುತಿಃ. ಭಕ್ತ್ಯಾ ಬೃಹಸ್ಪತಿಂ ಸ್ಮೃತ್ವಾ ನಾಮಾನೇತಾನಿ ಯಃ ಪಠೇತ್ ಅರೋಗೀ ಬಲವಾನ್ ಶ್ರೀಮಾನ್. पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत्। अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः। भक्त्या बृहस्पतिं स्मृत्वा नामानेतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। दयाकरः सौम्यमूर्तिः सुरार्चः कुङ्कुमद्युतिः।